श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं तृतीयोऽध्यायः ऋतुचर्याध्यायः। श्लोकः। ऋत्वोरन्तादिसप्ताह ऋतुसन्धिरिति स्मृतः तत्र पूर्वो विधिस्त्याज्य सेवनीयोपरक्रमात् असात्म्यजा हि रोगा स्युः सहसा त्यागशीलनात्। समासः। अन्त्यादिसप्ताहान् अन्त्यः च आदिः च अन्त्यादयौ सप्ताहौ अन्त्यादिसप्ताहौ ऋतोः सन्धिः ऋतुसन्धिः न सात्म्यजाः असात्म्यजाः सात्म्यात् जायन्ते इति सात्म्यजाः त्यागः शीलं येषां तस्मात् त्यागशीलनात्। सन्धिः। ऋत्वोः अन्त्यादिसप्ताहौ ऋत्वोरन्तादिसप्ताह विसर्गसन्धि ससजुषोरुः अन्त्यादिसप्ताहौ ऋतुसन्धिः अन्त्यादिसप्ताहावृतुसन्धिः ऋति अयवायावसन्धि एचोयवयावः ऋतुसन्धिः इति ऋतुसन्धिरिति विसर्गसन्धि ससजुषोरुः पूर्वः प्लस् विधिस्त्याज्यः पूर्वो विधिस्त्याज्यः विसर्गसन्धि हषि च विधिः प्लस् त्याज्यः विधिस्त्याज्यः विसर्गसन्धि विसर्जनीयस्य सः। सेवनीयः अपरः सेवनीयोपरः विसर्गसन्धि अतोरोरप्लुदादप्लुते अन्तर्लिङ्गविभक्तिवचनानि ऋत्वोः उकारान्तपुल्लिङ्ग सप्तमी विभक्ति द्विवचनम् अन्त्यादिसप्ताहौ अकारान्तपुल्लिङ्ग प्रथमा विभक्ति द्विवचनम् ऋतुसन्धिः इकारान्तपुल्लिङ्गं प्रथमा विभक्ति एकवचनम् इति अव्यय पूर्वः अकारान्तपुल्लिङ्गं प्रथमा विभक्ति एकवचनं विधिः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति एकवचनं त्याज्यः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति एकवचनं सेवनीयः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति एकवचनम् अपरः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति एकवचनं क्रमात् क्रियापदम् असात्म्यजाः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति बहुवचनं रोगाः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति बहुवचनं हि अव्यय स्युः क्रियापदम् त्यागशीलनात् अकारान्तपुल्लिङ्ग नपुंसकलिङ्ग पंचमी विभक्ति एकवचनं पदार्थः ऋत्वोः ऑफ द सीजन्स अन्त्यादिसप्ताहौ फर्स्ट एंड लास्ट 7 days ऋतुसन्धिः junction of 2 seasons iti like this पूर्व earlier vidhihi ritual त्याज्यः avoid सेवनीयः serve अपरः other क्रमात् in order असात्म्यजाः not सात्म्य रोगाः diseases अन्वयः ऋत्वोः अन्त्यादिसप्ताहौ ऋतुसन्धिः इति स्मृतः तत्र पूर्वविधिः त्याज्यः अपरः क्रमात् सेवनीयः हि सहसा त्यागशीलनात् असात्म्यजाः रोगाः स्युः। अर्थः The last 7 days of previous season with first 7 days of the next season is considered to be Ritusandhi, period of climatic transition. In this period, one should taper the regimens of previous Ritu
and practice those of the next Ritu in the gradual, phased manner. Immediate abandoning and adoption of regimens will cause various diseases due to improper adaptation. धन्यवादः.